नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं मेघदूतस्य पंचमभागस्य विषये आलोचनां कुर्मः। धूमज्योतिः सलिलमरुतां सन्निपातः कुमेघाः संदेशार्था कुपटुकरणैः प्राणिभिः प्रापणीयाः इत्योत्सुक्यादपरिगणयन् गुह्यकस्तं ययाचे कामार्ता हि प्रकृतिकृपणाश्चेतना चेतनेषु। नंबर 1, केषां चतुर्णां तत्त्वानां मेलनेन मेघसृष्टिर्जायते। धूमज्योतिः सलिलमरुतां। नंबर 2, धूमज्योतिः सलिलमरुताम् इत्यत्र विग्रहवाक्यं कथं भवति? धूमश्च ज्योतिश्च सलिलं च मरुच्च तेषां। नंबर 3, धूमज्योतिः सलिलमरुताम् इत्यत्र कीदृशः समासः भवति? इतरेतर द्वंद्व समासः भवति। नंबर 4, धूमज्योतिः सलिलमरुताम् इत्यत्र केन सूत्रेण इतरेतर द्वंद्व समासः भवति? चार्थे द्वंद्वाः इत्यनेन सूत्रेण। नंबर 5, सन्निपातः शब्दस्यार्थः कः? संयोगः अथवा समूहः। नंबर 6, सन्निपातः इत्यत्र उपसर्गौ कौ वर्तेते? सम नि च उपसर्गौ वर्तेते। नंबर 7, सन्निपातः इत्यत्र धातुः कः? पत धातुः। नंबर 8, सन्निपातः इत्यत्र प्रत्ययः कः? घञ प्रत्ययः। नंबर 9, सन्निपातः इत्यत्र कस्मिन्नर्थे घञ प्रत्ययो भवति? भावार्थे। नंबर 10, क्व कीदृशं पदं भवति? अव्ययपदं भवति। नंबर 11, अपरिगणयन् इत्यस्यार्थः कः? अविचारयन् अविमर्शयन्। पटु शब्दस्यार्थः कः? प्रवीणाः। नंबर 13, पटु शब्दयोगे विभक्तिः का भवति? सप्तमी विभक्तिः भवति। नंबर 14, करणानि विग्रहवाक्यं कथं भवति? क्रियन्ते कार्याणि एभिः इति करणानि। नंबर 15, करणम् इत्यत्र प्रत्ययः कः भवति? ल्युट् प्रत्ययः भवति। नंबर 16, करणम् इत्यत्र केन सूत्रेण ल्युट् प्रत्ययो भवति? करणाधिकरणयोश्च इत्यनेन सूत्रेण ल्युट् प्रत्ययः भवति। नंबर 17, पटुकरणैः अत्र विग्रहवाक्यं कथं भवति? पटूनि करणानि येषां तैः। नंबर 18, पटुकरणैः अत्र समासः कः? तृतीया तत्पुरुष समासः।
नंबर 19 गुह्यकाः कः यक्ष्याः। नंबर 20 ययाचे अत्र धातुः कः याचृयाचनायाम्। नंबर 22 प्रापणीया इत्यस्यार्थः कः प्रदानयोग्या। नंबर 23 कामार्ता कः मदनातुरः कामान्धः यक्ष्यः इत्यर्थः। नंबर 24 अत्र श्लोके कामार्ता कः यक्ष्यः। नंबर 25 प्रकृतिकृपणा इत्यस्यार्थः कः स्वभावदीना अथवा उचितानुचित विवेक शून्याः। नंबर 26 यांचा इत्युक्ते किम प्रार्थना अथवा याचना। नंबर 27 धूमज्योतिः इति श्लोके अलंकारः कः अर्थान्तरन्यासालंकारः। नंबर 28 सन्निपाताः इत्यत्र प्रकृति प्रत्ययम् निरूपयत सम प्लस नि प्लस पत प्लस घञ् भावार्थे भावे। नंबर 29 औत्सुक्य इत्यत्र कः प्रत्ययः भवति श्यय प्रत्ययः। नंबर 30 औत्सुक्य इत्यत्र केन सूत्रेण श्यय प्रत्ययो भवति गुणवचन ब्राह्मणादिभ्यः श्यय इत्यनेन सूत्रेण श्यय प्रत्ययः भवति। 31 यक्ष्य गुह्यकौ पर्यायवाचिनौ शब्दौ भवतः इति कः कोशः अंगीकरोति अमरकोशः। नंबर 32 यक्ष्य गुह्यकयोर्मध्ये कः भेदं कल्पयामास कालिदासः। नंबर 33 यक्ष्य गुह्यकयोः अभेदं कालिदासः केन न्यायेन अंग्यकरोत् गोबलिवर्दन्यायेन अंग्यकरोत्। नंबर 34 व्याधि दृष्ट्या कीदृशं यक्ष्यं निधिरक्षकम् इति वदन्ति गुह्यकम्। नंबर 35 मेघदूतस्य संदेष्टा यक्ष्यः कीदृशः यक्ष्यः भवति निधिरक्षकाः। नंबर 36 हि कस्मिन्नर्थे प्रयुज्यते हेतावधारणे इत्यस्मिन्नर्थे। नंबर 37 हि कीदृशम् अव्ययपदं भवति निश्चयार्थकम् अव्ययपदं भवति। नंबर 38 गुह्यक शब्दस्य विग्रहवाक्यं किम गुह्यति निधिं रक्ष्यति इति गुह्यकाः। नंबर 39 गुह्यकाः इत्यत्र धातुः कः गुह संवरणे इति धातुः। नंबर 40 गुह्यक इत्यत्र प्रत्ययः कः
नुळ् प्रत्ययाः। नंबर 41 गुह्यकाः इत्यत्र केन सूत्रेण नुळ् प्रत्ययो भवति? नुळ्तृचौ इत्यनेन सूत्रेण। नंबर 42 गुह्यकाः इत्यत्र कः आगमः भवति? यक् आगमः भवति। नंबर 43 गुह्यकाः इत्यत्र केन सूत्रेण यगागमः भवति? पुरुषोदरादिनि यथोपदिष्टम् इत्यनेन सूत्रेण। नंबर 44 कः कोशकारः यक्ष्यगुह्यकौ पर्यायवाचि शब्दत्वेन इत्युक्ते समानार्थक शब्दत्वेन नान्यकरोत्? अमरकोशकारः अमरसिंहः। कालिदास मते यक्ष्यगुह्यकौ कीदृशौ शब्दौ भवतः? पर्यायवाची अथवा समानार्थक शब्दौ च भवतः। नंबर 46 यक्ष्यगुह्यकौ एतौ द्वौ शब्दौ केन न्यायेन भेदौ कृतौ? गो बलिवर्धन्यायेन। नंबर 47 ये निधिं रक्षन्ति ते कीदृशाः भवन्ति? गुह्यकाः भवन्ति। यथा निधिं रक्षन्ति ये यक्ष्यास्तेषु गुह्यकसंज्ञकाः इति। नंबर 48 यक्ष्य गुह्यकयोः कीदृश भावः प्रतीयते? सामान्य विशेष भावः प्रतीयते। नंबर 49 कामार्ता समासः कः? तृतीया तत्पुरुष समासः। नंबर 50 कामार्ता विग्रहवाक्यं कथं भवति? कामेन आर्ता। चेतना चेतनेषु अत्र कीदृशी सप्तमी कृता? विषय सप्तमी कृता। प्रकृति कृपणाः विग्रहवाक्यं कथं भवति? प्रकृत्या कृपणाः। नंबर 53 प्रकृति कृपणाः केन सूत्रेण तृतीया तत्पुरुष समासः कृतः? प्रकृत्यादिभ्यरूपसंख्यानम् इत्यनेन सूत्रेण। नंबर 54 कस्मिन् विज्ञाने कालिदासः प्रवीणः आसीत्? रसायन विज्ञाने कालिदासः प्रवीणः आसीत्। नंबर 55 धूमज्योतिः इत्यत्र अलंकारः कः? विषमालंकारः। अस्मिन् श्लोके छन्दः किं? मंदाक्रांता छन्दः। अद्य एतावत्पर्यन्तं पंचम भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः षष्ठ भागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।